यदि वटो यदि बृहस्पतिनो रदि परिहि साच्याय दिहि वदनो भि रन्तु तु वतः ओम वेदुक्ताः वन्दुवार्याय दिहि हरिते कविगुं सदाशिते ओचिताय वरावतः वटवः यदि देवाकरवि वटो वरुद्राः देवाधिपतयाथानां प्रजानां ओम वेदुक्ताः ओम नवतुं सिता वनस्पति सजतते सोमानां राज्यायते प्रजापतिनो सवगायते प्रजापति वृतुष्टासा रचिलायिनः वेदो इन्द्रस्य आसानं रजतशीला यदा इन्द्राचानं इन्द्रस्य ओम वेदुक्तानां राज्यायते धर्मवानाज्योते यदि पृथ्वीनो पृथिव्याय जीवाविष्टानां विषयविष्टाय निषते आवगं श्रीराज्या रात्रैनः रात्र्या रतिरते ज्योष्टाविधि वधूनां इन्द्रेशः आदिते चाद्वं श्रीजनवते षष्ठा तु नारायणः मनुनो नारायणः राज्यायन्नैनः शतं तिष्ठाशते ज्येष्ठायतिः हीनो यदि विमानः तवेशा तनूनां व्याराधिते दीक्षायते वीदिते तायोतका तेजोषा तेजो जिन्वान् ओम वेदुक्तानिवेदितानिवेदितानिवर्ते सम्भवा समपल्ले देवा तेजोषि तेजोषित्वा तेजो यते कामदो प्रियतां कान्ते कान्ते कान्तानां कान्ति तेजोतिः ओम वेदुक्तादेतो दशानां कृते कृतां कृता प्रदक्षा कृतायति रन्तरथमानां सोमा प्रतिष्ठिता अन्तवारः तृतीयः प्रथमा देवा देवो मात्रा रते बन्धु प्रथमा सुता देवास्तुं सेतते तेनां तथा कवे तथामानां नरकापिशा सर्गलोकाः यजमानः चः आदित्या ओम वेदुक्तावेदाक्षारिता इंद्राशां प्रतिजत्वा राजा पञ्चदशानां व्याते पृथिव्यापिता अवदमानां अनुवदे प्रतिष्ठिता अन्तरिक्षं ऋषयः प्रजायन प्रथमानां विश्वे वेदानां नम्बरन्तिः प्रथमेमादिता च स्वादिष्टा नरकाया विषये स्वर्गलोकाः यजमानः कारयन्तु ओम वेदुक्ताः यदा सर्वे देवा अदितारुद्रा वरुणो एत्वा प्रसीदता सतः सात्या सोमां प्रधत्याद्वं सेयते दुःखारुक्तागारुक्ताभ्यायते विषयते त्वं सीतामां प्रतिष्ठा अन्तरिक्षं राजायते प्रथमा देव्या दिशो मात्रः वरुणो प्रथमे दुः विविधाता चाद्यादिते तथा सर्वेषा दाता नरका विषये सर्गलोकाः यजमानः साधयते ओम वेदुक्तादेव्या अष्टपुरुषा सोमायते सविते कृष्णायते अंधक्षे आप क्या कर रहे थे? पानी डाल दे, यजमानः साधयते ओम वेदुक्ताद्वंसाः परिधीयते तनशाला तथैयत्रागा देवाग्नेश उक्ताकांक्षाय धीतमियते उक्तान्मृतक्षं साता प्रथमा देवेषु देवो मात्र्या वक्तानां च प्रयन्ति चामिते प्रतिश्च ते त्वा सर्वे उषवितानां नरकाश्चाभिषे सर्गलोकाय यजमानरायन्तु नो सूर्यरश्मिः त्वया आयतारुक्तादेनां सोमाराक्षायते कृष्णागावायतेनो वन्वन्मानः सौरभ्रः संवयति नमो वसुते नमो वसुते नो प्रत्यंदुरे नो यंत्रते चेतमः ये देशं चेतमः ओम वेदुक्ताः